इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी उक्तवान् यत् स्वदेश निर्मितस्य विमानवाहक पोत आईएनएस विक्रांत इत्यस्य नौसेनायां सम्मेलनम् ऐतिहासिकमस्ति। सः उक्तवान् यत् आईएनएस विक्रांतस्य उपरि आरोहणे सति तस्मै या गर्वानुभूतिः अभवत् सा शब्दैः नाभिव्यञ्जते। भारतदेशः ब्रिटेनदेशं समुल्लंघ्य विश्वस्य पञ्चमः बृहत्तमः अर्थव्यवस्थायुतः देशः अभवत्। प्रधानन्यायाधीशेन उक्तं यत् उच्चतमन्यायालयेन चतुर्ष् दिवसेष् त्रिनवत्यधिकद्विशतोत्तर एकसहस्र प्रकरणानि सम्पादितानि। त्रयोविंशत्यधिकद्विसहस्रतमवर्षस्य पद्मप्रस्कारेभ्य नामांकनानां प्रपूरणम् अस्य मासस्य पञ्चदशदिनांकपर्यन्तं भविष्यति। गृहमन्त्रालयेन उक्तं यत् पद्मप्रस्कारेभ्य अनुशंसा नामांकनं च केवलं राष्ट्रिय पुरस्कार पोर्टलाख्ये व्यवफलके आभासीय माध्यमेनैव कर्तुं शक्यते। अपि च यथा राष्ट्रिय राजधानी क्षेत्र दिल्ली अस्ति तथैव उत्तरप्रदेशस्य लखनऊ इति क्षेत्रे राज्य राजधानी क्षेत्रत्वेन विकासः विधास्यते। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यद् कोविड सूच्यौषधं अवश्यमेव स्वीकुर्वन्तु, अनवधानतां च नैव आचरन्तु। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी उक्तवान् यत् स्वदेश निर्मितस्य विमानवाहक पोत आईएनएस विक्रांत इत्यस्य नौसेनायां सम्मेलनम् ऐतिहासिकमस्ति। श्रीमोदी उक्तवान् यत् आईएनएस विक्रांतस्योपरि आरोहणे सति तस्मै या गर्वानुभूतिः अभवत् सा शब्दैः नाभिव्यञ्जते। आईएनएस विक्रांतस्य नौसेनायां सम्मेलनत्वात् भारतदेशः तेषां राष्ट्राणां पंक्तौ समाविष्टः। एषां पार्श्वे विमानवाहक पोतस्य विशिष्टा विनिर्माण क्षमता अस्ति। अवसरेऽस्मिन् श्रीमता मोदिना भारतीय नौसेनायाः नूतनध्वजस्य अपि अनावरणं कृतम्। भारतदेशः ब्रिटेनदेशं समुल्लंघ्य विश्वस्य पञ्चमः बृहत्तमः अर्थव्यवस्थायुतः देशः अभवत्। ट्वीट सन्देशे वित्तमन्त्री निर्मला सीतारामनः उक्तवती यत् अन्ताराष्ट्रिय मुद्राकोषस्य अनुमानानुसारं भारतदेशः वर्षेऽस्मिन् अर्थव्यवस्थायाः क्षेत्रे वार्षिकाधारेण ब्रिटेनात् अग्रे निर्गतः। तदनुसारं भारतम् अमरीका चीन जापान जर्मनी देशानन्तरं पञ्चमं स्थानं धत्ते। श्रीमत्या सीतारामनेन निगदितं यत् दशवर्षपूर्वं भारतदेशः अस्यां सूचौ एकादशे स्थाने आसीत्, ब्रिटेनदेशश्च पञ्चमे स्थाने। स्वास्थ्यमन्त्री मनसुख मांडविया उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे परिष्कारः प्रदर्शनं परिवर्तनञ्चेति मन्त्रैः नूतनः भारतदेशः सफलतायाः इतिहासं लिखन्नस्ति। तेनोक्तं यत् देशः त्वरया आर्थिक महाशक्तिः जायमानः अस्ति। प्रधानन्यायाधीशेन उक्तं यत् उच्चतमन्यायालयेन चतुर्ष् दिवसेष् त्रिनवत्यधिकद्विशतोत्तर एकसहस्र प्रकरणानि सम्पादितानि। प्रधानन्यायाधीशः उमेश ललितः उक्तवान् यत् एतेष् प्रकरणेष् षडधिकैकशतं नियमित प्रकरणानि, चत्वारिंशदधिकचतुश्शत प्रकरणानि च स्थानान्तरितानि आसन्। बार काउंसिल ऑफ इंडिया इत्यनया अधिवक्तृसंस्थया प्रदत्तास् शुभकामनास् प्रधानन्यायाधीशः उक्तवान् यत् अमुं सन्देशं देशस्य सर्वेऽपि अधिवक्तारः प्राप्नुयुः यत् शीर्षन्यायालयः यथाधिकं प्रकरणानां निस्तारणस्य प्रयासः करोतीति। त्रयोविंशत्यधिकद्विसहस्रतमवर्षस्य पद्मपुरस्कारेभ्यः नामांकनानां प्रपूरणम् अस्य मासस्य पञ्चदशदिनांकपर्यन्तं भविष्यति। गृहमन्त्रालयेन उक्तं यत् पद्मपुरस्कारेभ्यः अनुशंसा नामांकनं च केवलं राष्ट्रिय पुरस्कार पोर्टलाख्ये व्यवफलके आभासीय माध्यमेनैव कर्तुं शक्यते। पुरस्काराणां च घोषणा अग्रिमवर्षस्य गणतन्त्र दिवसावसरे करिष्यते। पद्मविभूषण, पद्मभूषण, पद्मश्री च देशस्य सर्वोच्चतमाः नागरिक पुरस्काराः सन्ति। एतेषां घोषणा प्रतिवर्षं गणतन्त्र दिवसावसरे क्रियते। इमे पुरस्काराः कला,
साहित्य शिक्षा क्रीडा चिकित्सा सामाजिक कार्य विज्ञान आभियांत्रिकी व्यापार उद्योग क्षेत्रेषु च कृत विशिष्ट कार्येभ्यः प्रदीयन्ते। संस्कृतवार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। यथा राष्ट्रिय राजधानी क्षेत्र दिल्ली अस्ति तथैव उत्तर प्रदेशस्य लखनऊ इति क्षेत्रे राज्य राजधानी क्षेत्रत्वेन विकासः विधास्यति। मुख्यमंत्री योगी आदित्यनाथः ह्यः आवास अथ नागर नियोजन विभागेन सह आवास विकास परिषदा च सार्धं आभासीय माध्यमेन जाते समुपवेशने एतन्विषयक दिङ्निर्देशाः अयच्छत्। तेन लखनऊ मेट्रो इत्यस्य नवीन चरणीय कार्यारम्भस्यापि निर्देशः प्रख्यापितः। गृहमंत्री अमित शाह सोमवासरे मुंबई नगरस्य यात्रायां भविष्यति। महाराष्ट्रस्य उपमुख्यमंत्री देवेन्द्र फडणवीस उक्तवान् यत् केन्द्रीय मंत्री गणेशोत्सवे सम्मिलित भविष्यति। मध्याह्नानन्तरं श्री शाह पवई इति क्षेत्रे एकस्य विद्यालयस्य उद्घाटनम् अपि विधास्यति। श्री फडणवीसेन उक्तं यत् गृहमंत्री मुंबय्यां दलस्य केन्द्रिक समितेः उपवेशनस्य आध्यक्षमपि निर्वक्ष्यतीति। केन्द्र प्रशासनेन महिला कर्मकर्तृणां कृते शिशोः जन्मनः सद्यः अनन्तरं उतो वा प्रसवकाले शिशोः मृत्युत्वे सत्यपि षष्टिदिवसानां विशेषावकाशः प्रदास्यते इति घोषणा कार्मिक प्रशिक्षण विभागेन आदेशपुरस्सरं कृता। विभागेन दिवंगत शिशोः मातुः मनस्थितिं सुविचार्यैव घोषणै सह कृतेति स्पष्टीकृतम्। श्रीलंकायाः पूर्वराष्ट्रपतिः गोटाबाय राजपक्षे ह्यः रात्रौ बैंकॉकतः कोलंबो नगरं प्रति प्राप्तवान्। राजपक्षे जुलाई मासे श्रीलंकातः पलायितः आसीत् यदा प्रदर्शनकारिणः आर्थिक संकट विषये महान् रोषः प्रदर्शितवन्तः। प्रदर्शनकारिणश्च राष्ट्रपति भवनम् अधिकृतवन्तश्च। श्रीलंकां प्रति प्राप्तौ श्रीलंका सर्वकारस्य नैके मन्त्रिणः तस्य स्वागतम् अकुर्वन्। विपुल सुरक्षा चक्रे सः राष्ट्रपति भवनं प्राविशत् यत्र सः पूर्वं निवसति स्म। अष्टचत्वारिंशदधिकैकोनविंशे वर्षे श्रीलंका देशः स्वतन्त्रतां प्राप्नोत्। स्वाधीनतायाः अनन्तरं श्रीलंका देशः सम्प्रति विकट आर्थिक संकटग्रस्तो वर्तते। श्रीलंका देशे वैदेशिक मुद्रा भण्डारस्य नितान्ताभावो वर्तते तस्मादेव एतादृशं संकटं समुत्पन्नं जातम्। राष्ट्रपतिः श्रीमती द्रौपदी मुर्मुः अद्य भारतीय प्रौद्योगिकी संस्थाने देहल्याम् अवदत् यत् शिक्षायाः प्रौद्योगिक्याः क्षेत्रे भारतदेशेन स्वीयोत्कृष्ट क्षमता प्रदर्शिता अस्ति। अद्य राष्ट्रपतिः भारतीय प्रौद्योगिकी संस्थान देहल्याः हीरक जयन्ती समारोहस्य समापन कार्यक्रमे सम्मिलिता। तत्र तया इदमपि प्रोक्तं यत् प्रौद्योगिकी संस्थानानि भारतस्य गौरवत्वेन सन्ति। एतादृशैः संस्थानैः वैश्विकमञ्चे भारतस्य स्थितिः सुदृढीकृता वर्तते। मणिपुरे जनतादल युनाइटेड इत्यस्य दलस्य षट्सु पञ्च विधायकाः सत्तारूढे भाजपेति दले सम्मिलिताः। अधुना जनतादलस्य एकलः विधायकः मोहम्मद अब्दुल नासिरः एव तत्र अवशिष्टः अस्ति यः जनतादले वर्तते। मणिपुर विधानसभाध्यक्षेण पञ्चानामपि जनतादल विधायकानां विलयः भाजपेति दले स्वीकृतः। भाजपेति दले सम्मिलितानां विधायकानां कथनमस्ति यत् ते विहारे जनतादल राष्ट्रिय जनतादल दलाभ्यां मिलित्वा सर्वकारस्य घटनं कृतं तत् समीचीनं नास्ति इति। भारत प्रशांत क्षेत्रे चीनस्य वर्धमान प्रभावमध्ये संयुक्त राज्य अमेरिका देशेन अस्य मासस्य अन्तिम सप्ताहे प्रथमवारं यूएस पैसिफिक आइलैंड कंट्री समिट इत्यस्य आतिथ्यकरणस्य घोषणा कृता। ह्यः एव वाइडेन प्रशासनेन उद्घोषितं यत् शिखर सम्मेलनं सितंबर मासस्य अष्टाविंशति दिनांकात् एकोनत्रिंशत् दिनांकं यावत् वाशिंगटन नगरे आयोजयिष्यति। व्हाइट हाउस इत्यस्य सूचनानुसारं अमेरिकीय राष्ट्रपतिः जो बाइडेनः शिखर सम्मेलनस्य आतिथ्यं निभालयिष्यति। तत्र इदमपि प्रोक्तं यत् शिखर सम्मेलनमिदं प्रशांत द्वीपीय देशैः प्रशांत क्षेत्रेण च सह संयुक्त राज्यस्य गहनस्थायी सहभागितां प्रदर्शयिष्यति। अनेनैव सह संयुक्तेतिहासः मूल्यानि जनानां पारस्परिक सम्बन्धाश्च प्रगाढाः भविष्यन्ति।
इति वार्ताः।